प्रीत्या दैत्यः तव तनुमः प्रेक्षणात् सर्वतापि त्वामाराध्यन् अजितरचयन् अञ्जलिं सञ्जगाद। मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं व्यक्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये। तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽपि अत्स्योत्सेकं शमयितुमनाः दैत्यवंशं प्रशंसन्। भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वं सर्वं देहि इति तु निगदिते कस्य हास्यं न वा स्यात्। विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत् त्वां सदृप्यन्। यस्मादर्प त्रिपदपरिपूर्त्यक्षमः क्षेपवादान् बन्धं चासावगमदर्होऽपि गाढोपशान्त्यै। पादत्रय्या यदि न मुदितो विष्टपैनापि तुष्येद् इत्युक्तेऽस्मिन् भरद भवते दातुकामे ततोऽयं दैत्याचार्यः तव खलु परीक्षार्थिनः प्रेरणात्तं मामादेयं हरिरयमिति व्यक्तमेवा बभाषे। याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽभिदैत्यः। विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि सप्रार्पयत्तोयपूर्वं। निस्सन्देहं दितिकुलपतौ त्वयि अशेषार्पणं तत् व्यातन्वाने मुमुचुर्षयः सामरा पुष्पवर्षं। दिव्यं रूपं तव च ददिदं पश्यतां विश्वभाजा उच्चैरुच्चैः आवृतवदधीकृत्य विश्वाण्डभाण्डं। त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैः असि सदगुणात्यज्जलं विश्वलोकान्। हर्षोत्कर्षात् सुबहुननृते केचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली। तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेदैः भवतनुचरैः सङ्गता भङ्गमापन्। कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैः इति बलिगिरा ते पातालमापुः। पाशैर्बद्धं पदकपतिना दैत्यमुच्चैरवादीः तार्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि। पादं मूर्ध्नि प्रणय भगवन् इत्यगम्बं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन् अस्तवित्वाम्। दर्भोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिवविजयी वासवत्वं च पश्चात्। मत्सायुज्यं भज च पुनरिद्यन्वगृह्णाबलिं तं विप्रैसन्तानितमकवरः पाहि वातालयेश।
सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।